एवं बहुविधां चिन्ता चिन्तयित्वा महामतिः संस्रवे मधुरं वाक्यं वैदेह्या व्याजहारः। राजा दशरथो नाम रथकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिः इक्ष्वाकूणां महायशाः। राजर्षीणां गुणश्रेष्ठः तपसा चर्षभिः समः। चक्रवर्तिकुले जातः पुरन्दरसमो बलेः। अहिंसा रतिरक्षुद्रो घृणी सत्यपराक्रमः। उक्षेक्षेक्ष्वाकुकंसस्य लक्ष्मीमान् लक्ष्मवर्धनः। आञ्जनेयं महावीरं ब्रह्मविष्णुशिवात्मकं तरुणार्कप्रभो शान्तं रामदूतं नमाम्यहं। मर्कटेशमहोत्साहः सर्वशोकनिवारक शत्रुं संहर मां रक्ष त्रियं दापय मे प्रभो। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। हनुमान् अंजनासूनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुनत्सकः पिङ्गाक्षो अमितविक्रमः। वदतिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रश्च महात्मनः। पापकाले पठेन्नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवे सर्वत्र विजयी भवे।